क्रोधिना संवत्सरे उत्तरायणे श्रीधूमागमाघे पक्षे कृष्णपक्षे हृत्तायां विष्णोहमाहृत्तायां नक्षत्रं विष्णुरेव जायोगस्य ग्रहणं जैव सर्वविष्णुमयं जगतो वश्यदेव देवस्य भगवतो नारायणस्यार्कपरे बृहत्तमस्य परव्यूहैव अन्तर्यामिनः च स्वरूपगुणः श्रीभूनीलानायकाय श्रीवराहलक्ष्मीनृसिंहस्वामी दिव्याध्वर्यसहितः श्रीलक्ष्मी पद्मावती समेत वेंकटेश्वर स्वामिनः भृगोर्वासरे सायंकाले रात्रौ यजमानस्य मनोभिषेच्यर्थं स्वामिन् परिपूर्ण अनुग्रहगणायोगितावसिद्धं शेषाभिषेककिङ्कर्यं कृत्वा ओं सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं सम्भ्रमं विश्वदपरमादित्यं विश्वन्नारायणकं हरिं विश्वमेवेदं गुरुहत्तद्विश्वोपदेवदेवतं विस्पस्त्यात्मेश्वरकं शाश्वतकं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणपरः नारायणपरब्रह्मा तत्त्वन्नारायणपरः नारायणपरोध्याताध्यानं नारायणपरः नित्यकिञ्चित् दृश्यते सूर्यते विव अन्तर्बहिर्मुखम् अथो निश्यापितश्यान्तीनाभ्यानुपरतिष्ठतीं ज्वालमालाकुलम्भाति विश्वस्यायतनं महतं सन्ततिं शिलाभिः स्वलम्भात्यागोधरन्निवन् तस्यान्ते सुदीर्घं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये वर्णिशिखा अर्योर्भागवस्थितः नीलतो यतमध्यस्तादुज्ज्वललेखे विभास्वरां नीवारशोकवर्तन्वी पीताभासाप्यनुपमां तस्या शिखाया मध्ये परमात्मा व्यवस्थितः तद्ब्रह्म सचिवस्तः हरिश्रेन्द्रः सूक्ष्मरः परमस्वराड् तदगं सत्यं परं ब्रह्मा पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेदं विरूढाक्षं विश्वरूपाय वै नमो नमः ॐ नारायणाय विद्महे वाष्णप्रचोदयात् हरिः ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवां विश्वन्नारायणं देवमक्षरं भरवं प्रभं विश्वतः परमा नित्यं विश्वन्नारायणकं हरिं विश्वमेवेदं गुरुहत्तत्विश्वमपधीपतिं पदं विश्वस्यात्मेश्वरकं शाश्वतकं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणपरः नारायणपरब्रह्मा तत्त्वन्नारायणपरः नारायणपरो ध्याताध्यानं नारायणपरः यच्चकिञ्चजगत्सर्वं दृश्यते सूर्यते विव अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं धविगुं समुद्रेन्द्रं विश्वशम्भवां पद्मकोशप्रतीघासकं पपगञ्झात्कृतोमुखम् अधो निस्न्याविदश्यान्धीनाभ्यानुपरितिष्ठतीं ज्वालमालाकुलम्भाति विश्वस्यायतनं महत् सन्ततगं शिलाभिः स्तुतं भक्त्यागोचरन्निभं तस्यान्ते सुशिरगं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये वर्णिशिखा अनियोर्ध्वा व्यवस्थितः नीलतो यतमध्यस्थादुज्जुर्लेखे भास्वरां नीवारशोकवर्तन्वी पीताभासात्यनुपमाया मध्ये परमात्मा व्यवस्थितः सद्ब्रह्मः सचिवः हरिश्रेन्द्रः सूक्ष्मरः परमश्वराड् पृथगं सत्यं परं ब्रह्मा पुरुषं कृष्णपिङ्गलाम् ऊर्ध्वरेदं विरूढाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुनारायणं चक्रश्च नारायणं दिशश्च नारायणं पृथिव्यैश्च नारायणं ध्यावा पृथिव्यैश्च नारायणं नारायण एवेदघं निष्कलङ्को निराख्यातः शुद्धो देवो एको नारायणं तद्वितीयो भवति य एवं भेदान् प्रत्यघानं वृद्ध्यानन्दं प्रणवस्वरूपम् अकारमुकारमकार इति अधनित्यो नारायणस्वरूपाय वेदान्वयाय ते नमो नमः ॐ नमो भगवते वासुदेवाय ते नमो नमः सहस्रशीर्षस्वरूपाय ते नमो नमः ॐ आत्मा आर्षमन्धरभूद्रुवश्रेष्ठादिजातिः विशस्त्वा सर्वाभाजन् वस्त्राश्रमदिश्रयः इहै वै दिवाव्यतिष्ठा पर्वतगीवाभिचारिः
इंद्र इवेह ध्रुवसृष्टेह राष्ट्रमुदारयान् इंद्रायेण मदीधर ध्रुवं ध्रुवेण तस्मै देवा अधिभ्रवन्मयञ्झ ब्रह्मणस्पतिः ध्रुवाढ्यो ध्रुवाब्रूदेवी ध्रुवं विश्वा मिथुं जगतो ध्रुवाः पर्वता इमे ध्रुवो राजा विशावयम् ध्रुवन्ते राजा वरुणो ध्रुवन्ध्रेव बृहस्पतिः ध्रुवन्ध्र इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवान् ध्रुवं ध्रुवेण अभिषाभिषोमां वृषामहि अधोद इन्द्र केवले विशो बलिहुतस्खरतु पुरुषोत्तम वासुदेव स्वरूपाय श्री श्रीनिवास स्वामिनः अच्युत भ्रमणलोकसपूरी भ्रमजयक्षिषे यक्षिषे सर्वलोधानां श्रीवेङ्कटेशाय मङ्गलम् मंगलानां निवासाय दिव्यसूर्यत्विजाय चक्षुलक्ष्मीभरणाधाय श्रीमन्त्रसिंहाय मङ्गलम् मङ्गलाशासनमतीव्राचार्यपुरोगमे सर्वैश्च पूर्वैराचार्यै सकृतायास्तु मङ्गलम्। మంచి పాటలు పెట్టారు కదా అవశ్యం సూర్యః దివి సువర్ణ దివ్య మంత్ర వేదోక్తారాధనం యజమానస్యాః భారద్వాజోత్రోద్భవ సంగ్రహారంగే సరస